शुक्लाम्बरधरं विष्णुं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरुणामधिपस्य पालनीयं प्रजासु वृत्तिं जमयं तवेदितं सवर्णलिङ्गी विदितः समाजौ युधिष्ठिरं द्वैतवने मुनेचरः सखीनिव प्रीतियुजोऽनुजीविनः सखीनिव प्रीतियुजोऽनुजीविनः सखीनिव प्रीतियुजोऽनुजीविनः समानमानान् सुहृदश्च बन्धुभिः समानमानान् सुहृदश्च बन्धुभिः समानमानान् सुहृदश्च बन्धुभिः ससन्ततं दर्शयते गतस्मयः ससन्ततं दर्शयते गतस्मयः ससन्ततं दर्शयते गतस्मयः कृताधिपत्याम् इव साधुबन्धुताम् कृताधिपत्यामिव साधुबन्धुताम् कृताधिपत्यामिव पत्यामिव साधुबन्धुताम् सखीन् प्रीतियुजः अनुजीविनः समानमानान् सुहृदः च बन्धुभिः सह सन्ततं दर्शयते गतस्मयः कृत अधिपत्याम् इव कृत आधिपत्याम् इव साधु बन्धुताम् दर्शयते कः दर्शयते सः दर्शयते सः कथं भूतः सः गतस्मयः कान् दर्शयते कानिव दर्शयते कानिव दर्शयते सन्ततं क्रियाविशेषणम् बन्धुताम् अनुजीविनः प्रीतियुजः सखीन् इव अनुजीविनः प्रीतियुजः सखीन् इव सुहृदः बन्धुभिः समानमानान् सुहृदः बन्धुभिः समानमानान् बन्धुतां कृताधिपत्याम् इव सततं सन्ततं साधु दर्शयते गतस्मयः सः अनुजीविनः प्रीतियुजः सखीनिव सुहृदः बन्धुभिः समानमानान् इव बन्धुतां कृताधिपत्याम् इव च सन्ततं साधु दर्शयते गतस्मयः सः अनुजीविनः प्रीतियुजः सखीनिव बन्धुभिः समानमानान् सुहृदः बन्धुभिः समानमानान् सुहृदः बन्धुभिः समानमानानिव बन्धुताम् कृताधिपत्यामिव बन्धुतां कृताधिपत्यामिव सन्ततं साधु दर्शयते तर्हि इदानीं सः कथं
भृत्यैः सह मित्रैः सह बन्धुभिः सह व्यवहरति. So how is he actually, uh, showcasing his relationship? अनुजीविनः गतस्मयः स्मयः नाम अहङ्कारः, गतस्मयः नाम निरहङ्कारः. सः निरहङ्कारः भूत्वा नाम दिस ऑल जस्ट शो ऑफ दर्शयते, as it is being said to be दर्शयते, so that is he is showing off like that for others. That अनुजीविनः नाम भृत्यान् प्रीतियुजः सखीनिव, प्रीतियुजः नाम प्रीतियुक्तान् मित्राणि इव, प्रीतियुक्तानि मित्राणि इव. So he is treating his subordinates as like his close friends. प्रीतियुजः like his close friends. सुहृदः बन्धुभिः समानमानः. मित्राणि कथं सह भवति इत्युक्तौ बन्धुभिः सह समानमानः. यथा बन्धूनां मानं नाम गौरवं दीयते तद्वत्. So he is treating his friends equal to his relatives. So normally how will it be? The outer ring is your subordinates, then comes friends, then comes relations, like that, right? So he's treating his his subordinates as his friends. He's treating his friends equal to his relatives. Tarhi bandhun katham darshayate? Then how is he treating his real the innermost circle, the relatives? Bandhutam kritadhipatyam eva darshayate. Bandhutam बन्धुगणान् इत्यर्थः. बान्धवाः ये सन्ति तान् कृताधिपत्यामेव, as if they were only wielding power, as if they were the kings. So as if they were as if the relatives are taking decisions. So bandhutam कृताधिपत्यामेव santatam, every time, anaratam. Sadhu darshayate, akapatamiva darshayate, as if he has nothing to do with the kingdom or the power as the king, because he is projecting in such a way that as if the relatives are being the kings and he has nothing to do with anyone, and he has every good relationships with everyone. Sakhin ईकारांत पुल्लिंग सखी शब्द इकारांत सखा सखायः विशेष शब्दः. इकारांत पुंलिंग सखा शब्दस्य सखी शब्दस्य द्वितीया विभक्ति बहुवचनान्तं रूपम् इव अव्ययपदं प्रीतियुजः अकारांत जकारांत कस्य विशेषणं जकारांत प्रीतियुजः सखीनिव पुंलिंग जकारांत पुंलिंग प्रीतियुज शब्दस्य द्वितीया विभक्ति बहुवचनान्तं रूपम् अनुजीविनः नकारांत पुंलिंग अनुजीविन शब्दस्य द्वितीया विभक्ति बहुवचनान्तं रूपम् समानमानान् अकारांत पुंलिंग समानमान शब्दस्य द्वितीया विभक्ति बहुवचनान्तं रूपम् सुहृदः तकारांत पुंलिंग सुहृद शब्दस्य द्वितीया विभक्ति बहुवचनान्तं रूपम् बन्धुभिः च अव्ययपदं बन्धुभिः
उकारान्त पुंलिंग बंधु शब्दस्य तृतीया विभक्ति बहुवचनान्तं रूपं सः दकारान्त पुंलिंग तच्छब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं सन्ततं अव्ययम् अव्ययपदं दर्शयते दृशधातोः किं निजन्ते लटि प्रथमपुरुष एकवचनान्तम् पश्यति पश्यति इज विदाउट निच दर्शयते इज निच टू आत्मनेपदम् आत्मनेपदम् गतस्मयः अकारान्त पुंलिंग गतस्मय शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं कृताधिपत्याम् आकारान्त स्त्रीलिंग कृताधिपत्या शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् इव अव्ययपदं साधु उकारान्त नपुंसकलिंग साधु शब्दस्य प्रथमा विभक्ति एकवचनान्तं द्वितीया विभक्ति as it is the क्रिया विशेषण द्वितीया विभक्ति एकवचनान्तं रूपं बन्धुताम् आकारान्त स्त्रीलिंग बन्धुता शब्द द्वितीया विभक्ति एकवचनान्तं प्रीतियुजः प्रीत्या युज्यन्ते इति प्रीतियुजः तान् प्रीतियुजः समानं मानं येषां ते समानमानाः तान् समानमानान् अनुजीवन्ति अनुगत्य जीवन्ति इति अनु नाम अनुसृत्य इत्यभिप्रायः जीवन्ति इति अनुजीविनः गतं स्मयं गतः स्मयः यस्मात् सः गतस्मयः कृतम् आधिपत्यं कृताधिपत्यां बन्धुताम् आधिपत्यं कृतम् आधिपत्यं यस्याः सा कृताधिपत्या तां कृताधिपत्याम् अधिपतेरिदम् आधिपत्यं कृतम् आधिपत्यं यस्याः सा बन्धोः भावः बन्धुता अथवा बन्धूनां समूहः बन्धुता अत्र सखीनिव प्रीतियुजोनो जीविनः समानमानान् सुहृदश्च बन्धुभिः ससन्ततं दर्शयते गतस्मयः कृताधिपत्यामिव साधु बन्धुताम्